सत्य धीर कराब्जोत्थ ज्ञान वैराग्य सागर सत्य ज्ञानाख्य तरणी भासताम नो हृदंबरे। श्री जगन्नाथ दास श्रीवर्यम् स्वनेत्राभ्यां वीक्ष्य तेन प्रत्यक्षं हरिकथामृतसारं श्रुतः ज्ञानवन्तः। श्री जगन्नाथ दास श्रीवर्याय श्रीमन् मूलरामस्य दर्शनकारयितः महामहिमः एषः। मळखेड वासस्थः यतिकुल चक्रवर्ती श्रीमन्याय सुधाकर्तृ श्रीमद् जयतीर्थ आचार्यं प्रत्यक्षं वीक्षितः एषः। तिरुपतेः श्रीनिवासः अस्मै वैराग्यमूर्तये दर्शनं यच्छितुं नामधारणेन विना निरीक्षितवान्। एते एव श्री परमात्मनः प्रवर्तितः पीठः श्रीमदुत्तराधिमठस्य मठाधीशः श्री श्री सत्यज्ञानतीर्थ श्रीवर्यः। आगच्छन्तु अस्य चरित्रस्य भव्यव्यक्तित्वस्य दिग्दर्शनं कुर्मः। कुशानदीतटस्य समीपे निस्थस्य श्रीवर्यस्य जन्मस्थलं कोप्पळजिल्लायाः किन्नाळुग्रामे अस्य आराधनामहोत्सवे मिलामः।